श्रीगुरुभ्यो नमः श्रीरामरक्षास्तोत्रम् अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः राम रामाय नमः ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीलदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् अथ स्तोत्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामकुटमण्डितं सासितो न दनुर्भाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातुमाविर्भूतमजं विभुम् रक्षां पठेत प्राज्ञः पापघ्नीं सर्वकामदा शिरो मे राघव पा फालं दशरथात्मज कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुती घ्राणं मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदज्ञजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सग्धिनीहनुमत्प्रभुः उरुरघूत्थमः पातु रक्षः कुलविनाशकृत् जानुनीसेतुकृत्पातु जङ्घे दशमुखान्तकः पाद विभीषणश्रीध पाख वगज्जत्रैकमंत्रेण रामनारक्ष यंठे धारे करस्थसर्विद्धय वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् आव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामश्रीमान्सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलो पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रो दशरथस्यैतो भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठा सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमौ त्तसद्यधनुषा विशुस्पृशा वक्षयाशुनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः प्रतिसदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथान्नश्च रामः पातु लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमानप्रमेयपराक्रमः इत्येतानि जपेन्नित्यं नित्यं श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं सान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दनराम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुर्नाण्यं जानेनैव जानेन जाने, जाने, जाने। दक्षिणे लक्ष्मणो यस्य वामे जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजं तं राम रामेति मधुरं मधुरा शरम् आरुह्य शाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं मां भर्जनं भवबीजानामर्जनं सुखसम्पदां तर्जनं यमदूतानाम् राम रामे रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता चमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दा रामे चित्तलया सदा भवतु मे भो राम मामुद्धरा श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम सहस्रनामतस्तुल्यं रामनाम वरा ఇది రామరక్షాస్తోత్రం నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి